यः वयं प्रारम्भिकशब्दानां प्रारम्भिकसन्दर्भानाम् अध्ययनं कृतवन्तः, तेषाम् अभ्यासं कृतवन्तः। अत्र भवन्तः पश्यन्तः सन्ति अकारान्ताः शब्दाः। अद्यतनः विषयः एषः अस्ति। एतेषां शब्दानाम् उपयोगं कृत्वा वयं वाक्याभ्यासं कुर्मः। एकस्य एकस्य शब्दस्य एकम् एकं वाक्यं वयं निर्माणं कुर्मः, वाक्यस्य रचनां कुर्मः। तेन किं भवति? अभ्यासः भवति। यथा प्रारम्भे पुंसि शब्दान् पश्यामः। पुंसि इत्युक्ते पुंलिङ्गे। पुंलिङ्गे शब्दाः संस्कृते एते शब्दाः सन्ति। सरलतया दैनन्दिनव्यवहारे गुरुकुलेषु येषां शब्दानाम् अधिकतया प्रयोगः भवति, तेषां शब्दानाम् एव ग्रहणम् अत्र अस्माभिः कृतं वर्तते। अत्र शब्दः अस्ति विद्यालयः। मम विद्यालयः नगरे अस्ति। मम विद्यालयः ग्रामे अस्ति। विद्यालयः सुन्दरः अस्ति। विद्यालये छात्राः पठन्ति इति वाक्यं वयं वाक्यस्य रचनां कुर्मः। विद्यालयः अस्ति, आचार्यः अस्ति। विद्यालये आचार्यः पाठयति। विद्यालये आचार्यः पाठयति। चमसः अस्ति, हस्तः अस्ति। चमसः इत्युक्ते चमची इति वदामः खलु वयं, चमची। किञ्चित् शिरा इतस्ततः कुर्वन्ति चेत् अहं शृण्वन्तः सन्ति इति अवगच्छामि, यद्यपि ध्वनिः न श्रूयते अन्येषां। चमसः हस्तः। चमसः अस्ति, हस्तः अस्ति। चमसेन भोजनं करोमि। चमसः सुन्दरः अस्ति इति। हस्तः, हस्तेन लेखनं करोमि। हस्तस्य प्रयोगः। भोजनालयः, भोजनालयः। आचार्यः, आचार्यः भोजनालये भोजनं करोति। अथवा प्रत्येकस्य शब्दस्य भवन्तः पृथक् पृथक् वाक्याभ्यासं कर्तुं शक्नुवन्ति। मम पाठनसमये अपि भवन्तः स्वमनसा अन्यत्र चिन्तनम् अकृत्वा एतेषां शब्दानां वाक्यरचनां कुर्वन्तु। यथा नायकः, नायकः नृत्यं करोति। धावकः धावनं करोति। चिन्तकः चिन्तनं करोति। अध्यापकः गीतां पाठयति। अध्यापकः वेदं पाठयति। विनयः विनयेन शृणोति। परोपकारः, परोपकारः वयं परोपकारं कुर्मः। वयं परोपकारं कुर्मः। परिसरः शब्दः। विद्यालयपरिसरः सुन्दरः अस्ति। कटः, कटः इत्युक्ते चटाई इति भवति। कटः। बालका, मम गृहे कटः अस्ति। अस्माकं प्रकोष्ठे कटः अस्ति। कण्डोलः इति शब्दः। डालो इति अर्थः भाषायां, तदपि मया सरलं भवति। प्रारम्भिकान् छात्रान् इति विचिन्त्य तत्र स्थापितवान् अस्मि। कण्डोले फलानि सन्ति। ग्रन्थालयः, ग्रन्थालये पुस्तकानि सन्ति। शौचालयः, शौचालयस्य प्रयोगं कुर्मः। अन्यत्र अन्यत्र मलत्यागादिकं न कुर्मः। प्रचारकः, प्रचारकः संस्कृतं बोधयति। प्रचारकः संस्कृतसम्भाषणं करोति। गायकः गीतं गायति। अनया रीत्या एवं प्रकारेण प्रतिशब्दस्य वयम् अभ्यासं कुर्मः। लेखकः संस्कृतलेखं लिखति। लेखकः स्वाध्यायं करोति। लेखकः अस्ति, स्वाध्यायः अस्ति, अतः लेखकः स्वाध्यायं करोति। पराक्रमः जयः, पराक्रमं करोति, जयं प्राप्नोति। यः पराक्रमं करोति सः जयं प्राप्नोति। विश्वासः, विश्वासः शब्दः। यः विश्वासं करोति सः सफली भवति। तस्य जीवने सफलता आयाति।
इति रीत्या सामान्यतया अकारान्त पुल्लिंग शब्दानां वयम् अभ्यासं कृतवन्तः, एकम् एकं वाक्यस्य निर्माणं कृतवन्तः। इदानीं भवन्तः अपि एकम् एकं वाक्यं रचयन्तु इति मम अनुरोधः। साक्षात् मनसा अपि कुर्वन्तु, तथा च यत्र ये शब्दाः प्रदत्ताः सन्ति, अत्र ये शब्दाः दृश्यन्ते, तेषां शब्दानां प्रयोगं कृत्वा भवन्तः वाक्यरचनां कुर्वन्तु टिप्पणी पुस्तिकायां। तेन इतोपि अग्रे अभ्यासः भवेत्। तर्हि इदानीं वयं पश्यामः अग्रे एतेषां शब्दानां विभक्तिगतः प्रयोगः, एतेषां शब्दानां रूपाणि कथं भवति। संस्कृते शब्दरूपाणि भवन्ति, शब्दरूपं न जानीमश्चेत् तेषां प्रयोगाय संभवः न भवति। तेन वयं रूपाणि पश्यामः। अत्र अहं दर्शयामि। यथा अकारान्तः शब्द, अत्र नायकः शब्दः। अस्य रूपाणि पश्यन्तु। नायकः नायकाः, नायकं नायकान्, नायकेन नायकैः। इदानीं भवतां मनसि भावः जागरितः स्यात्, अत्र द्विवचनं किमर्थं नास्ति? अस्ति न वा? अत्र द्विवचनं सारल्याय सम्भाषणावसरे सामान्यतया द्विवचनस्य आवश्यकता प्रारम्भे न भवति। यद्यपि द्विवचनस्य महत्त्वम् अस्ति, महत्त्वं वर्तते, तथापि प्रारम्भे वयम् एकवचनस्य बहुवचनस्य च प्रयोगं कुर्मः। नायकः पठति, नायकाः पठन्ति, पठति पठन्ति। नायकः पठति, नायकः नृत्यति, नायकाः नृत्यन्ति। अहं नायकं पश्यामि, नायकं नायकान्, नायकेन नायकैः, नायकेन अहं नायकेन सह नृत्यं करोमि, अहं नायकेन सह नृत्यं करोमि। म नायक का साथ में, नायकेन सह साथ में इति अर्थः भवति। अहं नायकेन सह नृत्यं करोमि, अहं नायकैः सह, बहुवचनं नायकहरूका साथ में इति अर्थः। नायकैः सह गीतं गायामि, नायकाय नायकेभ्यः, अहं नायकाय धनं ददामि, अहं नायकेभ्यः धनं ददामि। नायकाय एउटा नायकलाई, नायकेभ्यः धेरै नायकलाई। नायकात् नायकेभ्यः, अहं नायकात् चित्रं स्वीकरोमि, अहं नायकेभ्यः चित्रं स्वीकरोमि। नायकस्य नाम सरोजः, नायकस्य नाम सरोजः। नायकानां गृहाणि सुन्दराणि सन्ति, नायकानां गृहाणि सुन्दराणि सन्ति। अत्र उत्तरमध्यमातः शास्त्री आचार्यपर्यन्तानां छात्राणाम् अपि उपस्थितिः वर्तते। उत्तरमध्यमा कक्षातः न्यूनकक्षायां ये सन्ति तेषां पञ्जीकरणं न भवति इति आदौ सूचना आसीत्। तेन वाक्यस्तरे अस्माकम् अभ्यासः प्रचलति सम्प्रति। अत्र तेषां कृते सरलम् एव भवेत्, तेषां कृते आनन्दस्य विषयः एव भवेत् इति अहं चिन्तयामि। अतः वाक्यस्तरे वचनस्तरे अपि वयं किञ्चित् अभ्यासं कर्तुम् अग्रे सरामः। नायके नायकेषु, नायके, नायके मम प्रीतिः अस्ति, नायकेषु मम भक्तिः अस्ति, स्नेहः अस्ति। केषु केषु अर्थेषु विभक्तीनां प्रयोगः भवति इत्येतदर्थम् अत्र अस्माभिः किञ्चित् वाक्यस्तरे अभ्यासः इति कृत्वा प्रदर्शितः वर्तते। तद् वयं पश्यामः। छात्रः तत्र प्रथमा विभक्ति, द्वितीया विभक्ति, तृतीया, चतुर्थी, पञ्चमी, षष्ठी सर्वेषाम् अपि विभक्तीनां सर्वासाम् अपि विभक्तीनां प्रयोगस्य अत्र भवन्तः पश्यन्तः सन्ति। उपपदविभक्तीनां प्रयोगः अपि अत्र प्रदर्शितः वर्तते। तस्य अभ्यासं वयं कुर्मः।
यथा प्रथमा विभक्तौ छात्रः परिश्रमी अस्ति, कर्ता अर्थे प्रथमा भवति, छात्रः परिश्रमी अस्ति, बालकः पठति, अहं पश्यामि इति। तत्र छात्र आचार्यं पृच्छति द्वितीया विभक्तौ कर्मणि द्वितीया इति सूत्रम्, कर्म अर्थे द्वितीया विभक्ति भवति। तथा च अन्य कुत्र कुत्र द्वितीया विभक्ति भवति, छात्रः आचार्यं पश्यति, अहं विद्यालयं गच्छामि, बालकः वनं गच्छति, शिक्षकः वेदं पाठयति इत्यादीनि वाक्यानि भवन्ति। भवन्तः अपि एकम् एकं वाक्यं चिन्तयन्तु। यथा अहम् अत्र अस्ति छात्रः आचार्यं पृच्छति, भवन्तः चिन्तयन्तु, छात्रः शिक्षकं पृच्छति, छात्रः जनकं पृच्छति। इदानीं पृच्छति क्रियाम् एव स्वीकुर्मः, अन्यस्य आवश्यकता नास्ति। छात्रः जनकं पृच्छति, छात्रः नायकं पृच्छति, छात्रः लेखकं पृच्छति, छात्रः प्रचारकं पृच्छति, छात्रः सेवकं पृच्छति, छात्रः अध्यापकं पृच्छति इति रीत्या अधिकानां वाक्यानां रचनां कर्तुं वयं शक्नुमः। तत्र प्रतियोगे अपि द्वितीया विभक्ति भवति, द्वितीया विभक्ति प्रतियोगे अपि भवति। यथा छात्रः विद्यालयं प्रति गच्छति, छात्रः नगरं प्रति गच्छति। भवन्तः एकमेकं वाक्यं चिन्तयन्तु। इदानीं कः कः कुत्र कुत्र प्रति गच्छति इति चिन्तयन्तु। यथा नायकः चित्रमन्दिरं प्रति गच्छति। तथा च भवन्तः अपि एकमेकं वाक्यं चिन्तयन्तु। जनकः क्षेत्रं प्रति गच्छति। तथा च युवकः क्रीडाङ्गणं प्रति गच्छति। अस्तु, अग्रे अपि भवन्तः एकम् एकं वाक्यं चिन्तयन्तु, तेन अभ्यासः भवति। तथा च परितः योगे अपि द्वितीया विभक्तेः प्रयोगः भवति। यथा विद्यालयं परितः भवनानि सन्ति। विद्यालयः अस्ति, विद्यालयस्य पुरतः, पृष्ठतः, दक्षिणतः, उत्तरतः सर्वत्र अपि परितः इत्युक्ते वरिपरि इति नेपाली भाषायां। परितः योगे अपि द्वितीया विभक्ति भवति। विद्यालयं परितः भवनानि सन्ति, ग्रामं परितः वृक्षाः सन्ति, नगरं परितः उद्योगानि सन्ति। एवं रीत्या परितः, ब्रह्माण्डं परितः वायु अस्ति, वायुसञ्चरणम् अस्ति। परितः योगे एकम् एकं वाक्यं भवन्तः चिन्तयन्तु। इदानीम् अस्ति उभयतः, उभयतः शब्दस्य प्रयोगः। उभयतः इत्युक्ते दुवैपटी। यथा मार्गः अस्ति, अत्र अपि वनम् अस्ति, मार्गस्य वामतः अपि वनम् अस्ति, मार्गस्य दक्षिणतः अपि वनम् अस्ति। इदानीं वाक्यं भवति मार्गम् उभयतः वनम् अस्ति, मार्गम् उभयतः वनम् अस्ति। विद्यालयम् उभयतः ग्रामम् अस्ति, ग्रामः अस्ति। अनया रीत्या भवन्तः एकम् एकं वाक्यं चिन्तयन्तु। प्रतिशब्दस्य, परितः शब्दस्य, उभयतः शब्दस्य प्रयोगं कृत्वा भवन्तः पञ्च वाक्यानि रचयन्तु इति गृहकार्यं। यद्यपि तद् गृहकार्यम् अहं द्रष्टुं न शक्नोमि, मेल् करिष्यन्ति चेत् तदपि द्रक्ष्यामि, चिन्ता नास्ति। परन्तु प्रतिशब्दस्य, परितः शब्दस्य, उभयतः शब्दस्य च प्रयोगं कृत्वा भवन्तः पञ्च वाक्यानां रचनां कुर्वन्ति। समीचीनम्? अस्तु, एतद् अवगतवन्तः। इदानीं तृतीयां पश्यामः। तृतीया विभक्ति सन्दर्भे शिक्षकः दण्डेन ताडयति। शिक्षकः अस्ति, दण्डः अस्ति। शिक्षकः अस्ति, दण्डः अस्ति, ताडयति। शिक्षकः दण्डस्य प्रयोगं कृत्वा ताडयति।
दंडम स्वीकरोति ताड़यति। अत्र ताडनस्य साधनं भवति दंडः, अतः अत्र तृतीया विभक्ति भवति शिक्षकः दंडेन ताड़यति। बालकः चमसेन भोजनं करोति, चमसेन। युवकः हस्तेन भोजनं करोति, हस्तः अस्ति, युवकः अस्ति, भोजनम् अस्ति, करोति। युवकः हस्तेन भोजनं करोति। समीचीनम्। शिक्षकः अस्ति, दण्डः अस्ति, ताडयति। शिक्षकः दण्डेन ताडयति। एकम् एकं वाक्यं चिन्तयन्तु अत्र भवन्तः। अत्र साधनार्थे तृतीया भवति। अत्र अहं येषाम् अत्र उपपद विभक्तीनां पदानां प्रयोगं कृतवान् अस्मि। एतदपि प्रायमात्रम् अस्ति, अन्ये अपि भवन्ति, परन्तु सहजतया सरलतया दैनन्दिन संस्कृतवाक्यव्यवहारे वयं येषां शब्दानाम् अधिकतया प्रयोगं कर्तुं शक्नुमः तेषाम् एव उपपदानाम् अत्र चयनं कृतं वर्तते। तत्र भवन्तः विचारयन्तु। तर्हि साधनार्थे भवन्तः 10 वाक्यानि रचयन्तु। समीचीनम्। साधनार्थे भवन्तः 10 वाक्यानि रचयन्तु। तथा सहयोगे अपि तृतीया विभक्ति भवति। छात्रः अस्ति, मित्रम् अस्ति, गच्छति। छात्रः अस्ति, मित्रम् अस्ति, गच्छति। छात्रः मित्रेण सह गच्छति। समीचीनम्। सह इत्यस्य साथमा इति अर्थः भवति। सह साथमा। बालकः जनकेन सह गच्छति। बालिका अग्रजेन सह गच्छति। नायकः नर्तकेन सह गच्छति। प्रशिक्षकः धावकेन सह गच्छति। मित्रं मित्रेण सह गच्छति। छात्रः शिक्षकेन सह गच्छति। गच्छति क्रियायाः एव प्रयोगं कृत्वा भवन्तः पञ्च वाक्यानां चिन्तनं कुर्वन्तु इदानीमेव। अन्यत्र चिन्तनम् अत्र चैट बॉक्स मध्ये किमपि उट्टङ्कनम् इदानीं मास्तु। मनः भ्रमति, अतिशीघ्रं मनः इतस्ततः भ्रमति। मनसः विषयः एव अस्ति संकल्प विकल्पः, इतस्ततः चिन्तयन्ति एव। परन्तु भवन्तः इदानीं संस्कृतकार्ये एव, संस्कृतसम्भाषणे एव मग्नाः तिष्ठन्तु इति अहं कामये। शिक्षकः सेवकेन सह आपणं गच्छति। अस्तु, इदानीं भवन्तः वदन्तु कः केन सह आपणं गच्छति इति वदन्तु। यथा जनकः पुत्रेण सह आपणं गच्छति, गुरुः छात्रेण सह आपणं गच्छति, तथैव अन्य कः कः केन सह आपणं गच्छति इति चिन्तयन्तु। अस्तु, अनया रीत्या चिन्तनं कर्तव्यम्। इदानीं विना अस्ति, विना योगे अपि द्वितीया विभक्तिरपि भवति। जलं विना जीवनं नास्ति। विद्यालयं विना पठनं न भवति। विद्यालयं विना छात्राः न भवन्ति। अत्र भवन्तः चिन्तयन्तु, शिक्षकं विना पाठः न भवति। शिक्षकः अस्ति, पाठः अस्ति। शिक्षकः नास्ति चेत् कथं पाठः भवति? शिक्षकं विना पाठः असम्भवः। एवं चिन्तयन्तु भवन्तः। जनकं विना, अस्तु क्षम्यतां, तृतीया विभक्ति चलति। जनकेन विना पुत्रः न भवति। मित्रेण विना आनन्दं न भवति। छात्रेण विना विद्यालयः न शोभते। भवन्तः चिन्तयन्तु, अस्तु, तर्हि अत्र वयं पठितवन्तः द्वितीया विभक्ति तृतीया विभक्ति विषये परिचर्चां कृतवन्तः। प्रतियोगे द्वितीया, परित उभयत योगे द्वितीया,
सः अर्थे साधन अर्थे विना योगे च तृतीया इति वयम् एतावत् पठितवन्तः। पठित्वा पठित्वा अत्र बिन्दवः सन्ति, येषां चिन्तनं कृत्वा कृत्वा भवतां मस्तिष्कमपि किञ्चित् परिश्रान्तः स्यात्। तर्हि इदानीम् एकां कथां श्रावयामि। समीचीनम्? एकां कथां शृणुमः, वयं मिलित्वा एकां कथां शृणुमः। एकां कथां श्रावयामि, भवन्तः ध्यानेन शृण्वन्तु। शशपुच्छं किमर्थं लघु भवति? शश इति खरायो, जानन्ति भवन्तः? शशपुच्छं किमर्थं लघु भवति इति विषये वयम् एकां लघुकथां शृणुमः। शृण्वन्ति सर्वे? आकाशनीलं महोदय सूचयतु मां, शृण्वन्ति वा, श्रूयते वा? श्रूयते एव। अस्तु अस्तु, तर्हि एकां लघुकथां शृण्मः। शशपुच्छं किमर्थं लघु भवति इति विषये कथा अस्ति, ध्यानेन शृण्वन्तु। कुत्रापि प्रस्थितः शशः मध्ये मार्गम् एकं जलाशयं प्राप्तवान्। शशः अस्ति, शशः गच्छति, मार्गे जलाशयः अस्ति। शशः लघु अस्ति, शशः जलाशयं कथं तरति? शशः विचारं करोति, जलाशयः विशाल अस्ति, एतस्य अपरतीरं कथं प्राप्तव्यं? जलाशयः विशालः अस्ति, अपरं तीरम् अहं कथं गच्छामि इति शशः चिन्तयति। तत्र शशः अत्रान्तरे तीरसमीपे कश्चन मकरः अस्ति। मकर इत्युक्ते गोयि। जलाशयस्य तीरे मकरः अस्ति। शशः मकरं पश्यति। मकरं शशः मकरं वदति। अत्र द्वितीया विभक्ति प्रयोगः अपि अस्ति। भो मकर, भवान् तु सुदृढः अस्ति, भवान् बलवान् अस्ति, भवतः परिवारः अपि विशालः अस्ति इति अहं श्रुतवान्, परन्तु इदानीं भवान् अत्र एकाकी किं करोति इति शशः मकरं प्रति उक्तवान्। शशः कं प्रति उक्तवान्? शशः मकरं प्रति उक्तवान्। मकरः उक्तवान्, तथा नास्ति भो, मम अन्ये अपि वंशजाः सन्ति, मम पुत्राः सन्ति, पौत्राः सन्ति, मम परिवारः सुविस्तृतः अस्ति इति मकरः शशं प्रति उक्तवान्। इदानीं शशः चिन्तयति, ओ परिवारस्य विषये एतेन कथितं चिन्तितं च, अग्रे मम कार्यं भविष्यति। तर्हि भवतः परिवारः विस्तृतः अस्ति चेत् तान् आह्वयतु इति शशः मकरं प्रति उक्तवान्। मकरः विचारितवान्, एषः अवसरः अस्ति, अहम् अवश्यं मम परिवारसदस्यान् आह्वयामि इति विचिन्त्य मकरः सर्वान् आहूतवान्। सर्वे आगतवन्तः, तत्र उपस्थिताः अभवन्। तर्हि शशः विचारितवान्, सर्वे एकत्र भवन्ति चेत् कथम् अहम् एतेषां गणनां कर्तुं शक्नोमि? क्रमेण पङ्क्तिबद्धरूपेण एते तिष्ठन्ति चेत् अहं गणनां करोमि इति शशः उक्तवान्। समीचीनं। जलाशयः अस्ति, सुविस्तृतः अस्ति, सर्वे मकराः तत्र समागताः। इदानीं चतुरः शशः मकराणां पङ्क्तिनिर्माणं कृतवान्। मकराः पङ्क्तिशः तत्र स्थितवन्तः। तत्र पुल् निर्माणम् अभूत्। समीचीनं। तत्र मकराणाम् आवली अस्ति। तत्र अत्र मकरः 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 इति कृत्वा यथा वानराः सेतुबन्धनं कृतवन्तः खलु, तथैव शशः चातुर्येण मकराणां सेतुनिर्माणं कृतवान्। इदानीं शशः उक्तवान्, तर्हि इदानीं भवन्तः तिष्ठन्तु, अहम् एकस्य मकरस्य उपरि गत्वा गणनां करोमि इति शशः उक्तवान्। क्रमेण 1 2 3 4 कृत्वा शशः जलाशयस्य अग्रे अग्रे गच्छति। जलाशयं शनैः शनैः क्रामति, जलाशयस्य तरणं करोति। अत्र विभज्य प्रयोगं कुर्मः। जलाशयस्य तरणं करोति। अन्तिमे एकः मकरः अस्ति, स अवगच्छति।
एषः शशः चातुर्येण स्वस्य कार्यं साधितवान् इति सः जानाति। अनन्तरं झटिति मुखम् उद्घाट्य शशकस्य पुच्छं सः गृह्णाति। पुच्छं तु पूर्वं तु दीर्घमासीत्, तेन गृहीतं। ततः आरभ्य अद्य पर्यन्तं शशपुच्छं लघु भवति। अवगतः वा? मकरेण गृहीतम् इति कारणेन यद् अवशिष्टं शशपुच्छं तद् इदानीं लघु भवति इति कथा वयं श्रुतवन्तः। कथाश्रवणमाध्यमेन सम्भाषणमाध्यमेन च तत्र निबन्धानां पठनम् आलेखानां पठनं तेन भाषाभ्यासः इतोपि विस्तृततया सुमहत् भवति। अस्तु तर्हि इदानीं वयं चतुर्थी विभक्तिं पश्यामः। समीचीनम्? अस्तु। जनकः पुत्राय धनं ददाति। जनकः अस्ति, पुत्रम् अस्ति, पुत्रः अस्ति, धनं ददाति। जनकः पुत्राय धनं ददाति। जनकः पुत्राय वस्त्रं ददाति। जनकः पुत्राय फलं ददाति। जनकः पुत्राय पुस्तकं ददाति। भवन्तः वाक्यं चिन्तयन्तु। जनकः पुत्राय अन्यत् किं किं ददाति? जनकः पुत्राय उपनेत्रं ददाति। जनकः पुत्राय घटी ददाति। जनकः पुत्राय पुस्तकं ददाति। चिन्तयन्तु भवन्तः, जनकः पुत्राय किं किं ददाति इति। ददाति क्रियाया प्रयोगं कृत्वा अपि वाक्यरचनाभ्यासं कुर्मः। समीचीनं? छात्र शिक्षकाय धनं ददाति। शिक्षकः छात्राय पुस्तकं ददाति। राष्ट्रसेवकः राष्ट्राय जीवनं ददाति। वाक्यचिन्तनं कुर्वन्तु भवन्तः। धनिकः दरिद्राय धनं ददाति। समीचीनं? दानार्थे चतुर्थी विभक्तेः प्रयोगः भवति। कः कः कस्मै कस्मै किं किं ददाति इति विषये 10 वाक्यरचनां कुर्वन्तु। एतत् एव गृहकार्यमपि अस्ति। 10 वाक्यानां रचनां कुर्वन्तु। तत्र उट्टङ्कनं कृत्वा अथवा चित्रं स्वीकृत्य मम मेसेंजर मध्ये मेल कुर्वन्ति चेत् अहं पश्यामि, SMS कुर्वन्ति चेत् अहं पश्यामि। टिप्पणी पुस्तिकायां लिखन्तु, चित्रं स्वीकृत्य प्रेषयन्ति चेत् तदपि द्रष्टुं शक्यते। समीचीनं? तथा च अत्र पश्यामः, रुच् इस् कृत् इति अत्र स्थानं न भवति। अत्र पावर पॉइंट मध्ये उट्टङ्कनं कर्तव्यं, किञ्चित् कष्टमपि अस्ति इति मया अनुभूतम्। अत्र सामग्री निर्माण वेलायां तत्र संकेतरूपेण मया लिखितं रुच् इति रुचिः रोचते। यथा बालकाय मोदकं रोचते, रुचि योगे चतुर्थी भवति। रोचते इत्युक्ते मन पर्छ। गणेशाय मोदकं रोचते, बालकाय चाकलेहं रोचते। समीचीनं? बालकाय कदलीफलं रोचते। कस्मै किं रोचते भवन्तः चिन्तयन्तु। गणेशाय मोदकं रोचते, रामाय भ्रमणं रोचते, अर्जुनाय किं रोचते चिन्तयन्तु, दशरथाय किं रोचते चिन्तयन्तु। रुचि, यत्र रुचिः भवति तत्र चतुर्थी विभक्ति भवति। जनकाय भ्रमणं रोचते, सज्जनाय पठनं रोचते, साधकाय ध्यानं रोचते, साधकाय चिन्तनं रोचते, लेखकाय लेखनं रोचते। अनया रीत्या कस्मै किं रोचते इति पञ्च वाक्यानां रचनां भवन्तः कुर्वन्तु सावधानतया। इस् इत्युक्ते ईर्ष्या।
इस इच्छा इच्छा अर्थे ईर्ष्या अर्थे अपि किं भवति चतुर्थी विभक्ति भवति क्रोध योगे क्रुध्यति यथा क्रोध योगे अपि चतुर्थी विभक्ति भवति दुर्योधनः अर्जुनाय क्रुध्यति दुर्योधनः अर्जुनाय क्रुध्यति क्रोधं करोति दुष्टः सज्जनाय क्रुध्यति रामः रावणाय क्रुध्यति अत्र रामस्तु क्रोधं न कुर्यात् रावणः रामाय क्रुध्यति कंसः कृष्णाय क्रुध्यति भवन्तः परस्परं विचारयन्तु कः कः कस्मै कस्मै क्रुध्यति इति तत्र पञ्चवाक्यरचनां कुर्वन्तु समीचीनम् एकस्य एकस्य अपि बिन्दोः वाक्यरचनाभ्यासं कुर्वन्तु सम्भाषणाभ्यासं तेन एव भवति द्रुहयोगे द्रुह्यति दुष्ट सज्जनाय द्रुह्यति द्रोहं करोति द्रोह इत्युक्ते कोलाहलम् अपभाषणं दुष्टभाषणं वा रोषः वा रिस् इति वदामः खलु वयं द्रोहं कोलाहलं रिष्पूर्वकं व्यवहारं करोति चेत् तद् भवति द्रुह्यति दुष्टः सज्जनाय द्रुह्यति दुष्टः सज्जनाय द्रुह्यति तदभूत् कंसः कृष्णाय द्रुह्यति तथैव राक्षसः देवाय द्रुह्यति कः कः कस्मै कस्मै द्रुह्यति इत्यत्र भवन्तः पञ्चवाक्यरचनां कुर्वन्ति समीचीनम् ईर्ष्या योगे अपि चतुर्थी विभक्ते प्रयोगः भवति यथा ईर्ष्यति दुर्जनः सज्जनाय ईर्ष्यति दुष्टः सज्जनाय ईर्ष्यति रामः लक्ष्मणाय लक्ष्मणः दुष्टाय राक्षसाय ईर्ष्यति अनया रीत्या अत्र अकारान्त शब्दस्य एव इदानीं सन्दर्भः वर्तते अत्र आकारान्त स्त्रीलिङ्ग शब्दस्य अपि प्रयोगः भवति इकारान्त उकारान्त शब्दानाम् अपि अग्रे प्रयोगः अस्ति अत्र वयम् अकारान्त शब्द सन्दर्भे एव प्रारम्भे अभ्यासं कुर्मः तथा नमः योगे अपि चतुर्थी भवति नमः एतत्तु भवन्तः जानन्ति एव कृष्णाय नमः श्रीकृष्णाय वयं नुमः इत्यत्र नुमः अपि नमः अर्थे एव अस्ति कृष्णाय नमः महादेवाय नमः शिवाय नमः गणेशाय नमः गुरवे नमः तस्मै श्री गुरवे नमः तत्र मित्राय नमः शिक्षकाय नमः जनकाय नमः छात्राय नमः शिक्षकः अपि छात्रं नमति छात्राय नमः सेवकाय नमः नायकाय नमः धावकाय नमः लेखकाय नमः नर्तकाय नमः अनया रीत्या नमः योगे अपि चतुर्थी विभक्ति भवति नमः योगे भवन्तः दशवाक्यानां रचनां कुर्वन्तु समीचीनं नमः योगे दशवाक्यानां रचनां कुर्वन्तु अत्र निमित्तार्थे अपि चतुर्थी भवति यथा एतत् कार्यं कस्य निमित्तम् अस्ति पठनाय बालकः पठनाय पुस्तकं क्रीणाति पुस्तकं किमर्थं क्रीणाति पठनाय क्रीणाति पढ़नका लागि बालकः अस्ति पुस्तकम् अस्ति क्रीणाति किमर्थं क्रीणाति बालकः पठनाय पुस्तकं क्रीणाति एवं रीत्या निमित्तार्थे अपि चतुर्थी विभक्ति भवति लेखकः प्रकाशनाय लेखं लिखति लेखकस्य उद्देश्यं निमित्तं भवति किमर्थं प्रकाशनाय तथा च अनया रीत्या वयं चतुर्थी विभक्ते अपि अभ्यासं कृतवन्तः इदानीं निमित्तार्थे अपि भवन्तः पञ्चवाक्यानां रचनां कुर्वन्तु
इदानीम् अस्ति पंचमी विभक्ति सेवकः धनिकात् अन्नं प्राप्नोति। सेवकः धनिकात् अन्नं प्राप्नोति। शृण्वन्ति वा सर्वे अपि? गोविंद महाभागः। अस्तु गणेश सर अत्र मम पुरतः दृश्यते। शृण्वन्ति शृण्वन्ति महोदय, उत्तमतया शृण्वन्ति, भवान् तत्र अनुवर्तताम्। अस्तु अस्तु तर्हि गोविन्दं पश्यामि तथा च गणेश महाभागं च पश्यामि, अन्यान् न पश्यामि इदानीम्। अहं केवलं पाठयन् अस्मि। अस्तु तर्हि सेवकः धनिकात् अन्नं प्राप्नोति। अत्र पंचमी विभक्ति विच्छेद अर्थे सामान्यतया अपादान इति शब्द प्रयुज्यते। इदानीं व्याकरणसूत्रस्य प्रयोगम् अहं न करोमि। त्यो बाट इति नेपाली भाषायां सेवकः धनिकात् अन्नं प्राप्नोति। सेवकः अस्ति, अन्नं प्राप्नोति। कस्मात् प्राप्नोति, को बाट पाउँछ, कसबाट पाउँछ इति अर्थे धनिकात्। धनिकः धनिकात्, रामः रामात्, ग्रामः ग्रामात्, नायकः नायकात्, लेखकः लेखकात् इति सर्वेषाम् अपि अकारान्त शब्दानां रूपं समानं भवति। सेवकः धनिकात् अन्नं प्राप्नोति। सेवकः धनिकात् वस्त्रं प्राप्नोति। भवन्तः वाक्यरचनां कुर्वन्तु। सेवकः धनिकात् गृहं प्राप्नोति। सेवकः धनिकात् किं किं प्राप्नोति इति भवन्तः चिन्तयन्तु। सेवकः धनिकात् किं प्राप्नोति? गृहं प्राप्नोति। सेवकः धनिकात् किं प्राप्नोति? वस्त्रं प्राप्नोति। सेवकः धनिकात् चिन्तयन्तु किं प्राप्नोति? किं किं प्राप्नोति इति भवन्तः चिन्तयन्तु। यत् किमपि सा प्राप्नोति। फलं प्राप्नोति, जलं प्राप्नोति, भोजनं प्राप्नोति, घटीं प्राप्नोति, यत् किमपि सा प्राप्नोति। तथा एकां क्रियां स्वीकृत्य अपि बहूनां वाक्यानां रचनां कर्तुं वयं शक्नुमः, पारयामः। तत्र अभ्यासस्य आवश्यकता भवति। यत्र भवन्तः तिष्ठन्ति, यत्र भवन्तः सम्भाषणं कुर्वन्ति, यत्र भवन्तः विश्रामं कुर्वन्ति, तत्र सर्वत्र संस्कृतेन चिन्तनं प्रथमं सोपानं। तत्र जनार्दन हेगडे महोदयः तत्र वदति स्म, चमुकृष्ण शास्त्री महोदय अपि वदति स्म, वयं सम्भाषणे अस्माकं किञ्चित् प्रारम्भे भयम् अनुभवामः। अहं वदामि, किञ्चित् त्रुटिः भवति वा, मम दोषम् अन्ये पश्यन्ति वा, अहम् अशुद्धं वदामि चेत् जनाः किं चिन्तयन्ति, मित्रं किं चिन्तयति, गुरुः किं चिन्तयति इति भयं भवति आदौ। तत् सामान्यं। परन्तु भयं परित्यज्य आनन्दम् अनुभूय, आनन्दं खलु ब्रह्म। तत्र तैत्तरीयोपनिषदि उक्तम् अस्ति, आनन्दं ब्रह्मणो विद्वान् न विभेति कदाचनेति। यः आनन्दम् अनुभवितुम् इच्छति, परब्रह्मादि गन्तुम् इच्छति, स भयं न अनुभवति। साधकः कदापि भयस्य अनुभवं न करोति इति उपनिषद् वदति। अतः वयं संस्कृत साधकाः, संस्कृत सेवकाः, वयं भयं परित्यज्य सहजतया सम्भाषणं कुर्मः। सम्भाषणे किञ्चित् क्लेशः भवति चेत् मनसा चिन्तयामः। अस्माकं चिन्तनम् अपि संस्कृतेन भवेत्। स्वप्ने अपि वयं संस्कृतेन सम्भाषणं कुर्मश्चेत्, स्वप्ने अपि संस्कृतेन भाषमाणाः वयं भवामश्चेदेव अस्माकं सम्भाषणं सुष्ठु भवति, सम्भाषणस्य आरम्भः भवति। निपुणा तु वयं कदापि न भवामः। अहमपि महान् मन्दः अस्मि, मम मौढ्यं भवन्तः जानन्ति एव, इदानीमपि श्रुत्वा श्रुत्वा अपि जानन्ति एव। त्रुटयः भवन्ति सर्वेषां, परन्तु भयं त्यक्त्वा अभ्यासः विधेयः। सेवकः धनिकात् अन्नं प्राप्नोति। भय अर्थे अपि पंचमी विभक्ति भवति। अत्र भय शब्द अस्ति खलु। बाली रामात् बिभेति। बिभेति इति क्रियापदं भवति। भय अर्थे बिभेति। बाली रामात् बिभेति। दुर्जनः सज्जनात् बिभेति। मेघनादः लक्ष्मणात्
बिभेति। दुर्योधनः दुर्योधनः भीमात् बिभेति। कः कः कस्मात् बिभेति इति भवन्तः चिन्तयन्ति वा इदानीं? भवन्तः अपि वाक्यं चिन्तनं कुर्वन्तु, वाक्यस्य चिन्तनं कुर्वन्तु। कर्णः अर्जुनात् बिभेति, कंसः कृष्णात् बिभेति, भस्मासुरः महादेवात् बिभेति। कः कः कस्मात् बिभेति इति भवन्तः चिन्तयन्तु। बिभेति इति क्रियाया प्रयोगं कृत्वा पञ्चवाक्यरचनां कुर्वन्ति भवन्तः। समीचीनं? पञ्चवाक्यानां रचनां कुर्वन्तु। रक्षा, रक्षा इति रक्षति, रक्षति। गुरुः पापात् रक्षति, गुरुः पापात् रक्षति। शास्त्रम् अज्ञानात् रक्षति, ज्ञानं दोषात् रक्षति। जनकः पुत्रं दोषात् अज्ञानात् रक्षति इति रक्षा अर्थे अपि किं भवति? पंचमी विभक्ति भवति। अत्र भवन्तः वाक्यरचनां कुर्वन्तु, वाक्यचिन्तनं कुर्वन्तु। अत्र बहिः अर्थे यथा प्रकोष्ठः, प्रकोष्ठात् बहिः वृक्षः अस्ति, प्रकोष्ठात् बहिः वृक्षः अस्ति, प्रकोष्ठात् बहिः प्राङ्गणम् अस्ति। अत्र बहिः अर्थे पंचमी विभक्ति भवति, तत्रापि भवन्तः चिन्तयन्तु। देशात् बहिः, स्वदेशात् बहिः भयं भवति, एतत् भवन्तः चिन्तयन्तु। बहिः अर्थे अपि भवन्तः वाक्यरचनां कुर्वन्तु। ऋते, ज्ञानात् ऋते मुक्ति नास्ति। अत्र वेदवचनम् अस्ति खलु, ऋते ज्ञानान्न मुक्ति। संस्कृतस्य विशेषता वर्तते, अत्र कर्ता कर्म क्रिया यत्र कुत्रापि स्थापयन्तु भवति। अन्यासु भाषासु एषा व्यवस्था नास्ति। तत्र संस्कृते अन्वय परंपरा अस्ति, अन्वयं कृत्वा अवगन्तुं शक्यते। ऋते ज्ञानान्न मुक्ति इति श्रुतौ। ज्ञानात् ज्ञानात् ऋते मुक्तिः नास्ति, सत्संगात् ऋते भक्तिः नास्ति, सत्संगात् ऋते आनंदम नास्ति, कृष्णात् ऋते शांति नास्ति। ऋते, ऋते इत्युक्ते त्यो भन्दा भिन्न अथवा त्यसलाई छोड्दा, त्यो नहुँदा इति अर्थे ऋते अर्थे अपि पंचमी विभक्ति भवति। मित्रस्य ऋते अहम न जीवामि इत्यादि रीत्या ऋते अर्थे पंचमी विभक्ति भवति। भवन्तः पंच वाक्यानां रचनाम् अत्र कुर्वन्ति। समीचीनम्। आरभ्य योगे पंचमी विभक्ति भवति। आरभ्य योगे, अद्य आरभ्य संस्कृतं वदामि। आरभ्य योगे अपि ग्रामात् आरभ्य नगरपर्यन्तं जनाः संस्कृतं वदन्ति। ग्रामात् आरभ्य नगरपर्यन्तं जनाः सम्भाषणं कुर्वन्ति। आरभ्य इत्यत्र अपि पंचमी विभक्ति प्रयोगः भवति। भवन्तः अस्य अपि अभ्यासं कुर्वन्ति। इदानीं वयम् अकारान्त पुल्लिंग शब्दस्य परिचर्चां कुर्वन्तः षष्ठी विभक्तिं पश्यामः। रामः दशरथस्य पुत्र अस्ति। अत्र सम्बन्धे षष्ठी विभक्ति भवति। दशरथस्य पुत्र रामः, रामस्य पिता दशरथः। कृष्णस्य सखा अर्जुनः, अर्जुनस्य गुरुः द्रोणः। अत्र सम्बन्धः परस्पर भवति, तत्र षष्ठी विभक्ते प्रयोगः भवति। समीचीनं। दुर्योधनस्य सखा कर्णः। कः कः कस्य कस्य किं किम् अस्ति इति विषये भवन्तः वाक्यचिन्तनं कुर्वन्ति। अस्य प्रयोगं कृत्वा 10 वाक्यानां रचनां भवन्तः कुर्वन्ति इति अहं चिन्तयामि। एतद् गृहकार्यं। तत्र आदौ गुरवः वदन्तः आसन्
गृहकार्यमपि भवेत् इति तत्र चिन्तनम् आसीत्। अद्यतनपाठे गृहकार्याणाम् आधिक्यं वर्तते। अत्र भवन्तः यावत् अधिकं गृहकार्यं कुर्वन्ति, अभ्यासं कुर्वन्ति, तावत् भवन्तः संस्कृतेन सह तिष्ठन्ति, संस्कृतेन सह भवन्ति। अतः भवतां कृते गृहकार्यमपि लाभाय एव भवेत् इति अहं चिन्तयामि। अत्र मया लिखितम्, अहं लिखितवान् अस्मि प्रीप्रीदवा, पुरतः पुप्रीदवा, पुरतः, पृष्ठतः, दक्षिणतः, वामतः इत्यत्र अपि षष्ठी विभक्तेः प्रयोगः भवति। यथा गृहस्य, विद्यालयस्य पुरतः, पुरतः इत्युक्ते अगाडि, विद्यालयस्य पुरतः मुख्यद्वारम् अस्ति, विद्यालयस्य पुरतः मार्गः अस्ति। किं किम् अस्ति भवतः विद्यालयस्य पुरतः, किं किम् अस्ति इति भवन्तः चिन्तयन्तु। विद्यालयः अस्ति भवतां सर्वेषां, विद्यालयस्य पुरतः मार्गः अस्ति, विद्यालयस्य पुरतः भवनम् अस्ति, विद्यालयस्य पुरतः मन्दिरम् अस्ति, विद्यालयस्य पुरतः नगरम् अस्ति, विद्यालयस्य पुरतः किं किम् अस्ति इति भवन्तः चिन्तयन्तु। समीचीनं। पृष्ठतः, पृष्ठतः, विद्यालयस्य पृष्ठतः वनम् अस्ति, विद्यालयः अस्ति, वनम् अस्ति। कुत्र अस्ति? विद्यालयस्य पृष्ठतः पछाडि, पुरतः अगाडि, पृष्ठतः पछाडि। विद्यालयस्य पुरतः मन्दिरम् अस्ति, विद्यालयस्य पृष्ठतः वनम् अस्ति, विद्यालयस्य पृष्ठतः नदी अस्ति, विद्यालयस्य पृष्ठतः किम् अस्ति, किं किम् अस्ति इति भवन्तः विचार्य वाक्यरचनां कुर्वन्तु। पुरतः योगे पञ्चवाक्यानि, पृष्ठतः योगे अपि पञ्चवाक्यानां रचनां कुर्वन्तु। दक्षिणतः, दक्षिणतः इति दाहिने पटि, दक्षिणतः वामतः, विद्यालयस्य दक्षिणतः दाहिने पटि इति अर्थः। विद्यालयस्य दक्षिणतः भोजनालयः अस्ति, उपाहारमन्दिरम् अस्ति, विद्यालयस्य दक्षिणतः विपणिः अस्ति। एवं रीत्या विद्यालयस्य वामतः देब्रेपटि, विद्यालयस्य वामतः यानम् अस्ति, विद्यालयस्य वामतः कार्यालयभवनम् अस्ति, विद्यालयस्य वामतः क्रीडाङ्गणम् अस्ति। कस्य कस्य पुरतः, पृष्ठतः, दक्षिणतः, वामतः किं किम् अस्ति इत्यत्र भवन्तः पञ्च वाक्यानां रचनां कुर्वन्ति। समीचीनं। पञ्च रचनाभ्यासं कुर्वन्ति। एकं मित्रं वाक्यरचनां कृत्वा अपरं मित्रं श्रावयति इति अपि कर्तुं शक्यते। भवान् मम वाक्यं शृणोतु, अहं पञ्चवाक्यानि वदामि, भवन्तः शृणोति, पुनः भवान् पञ्चवाक्यानि वदति, अहं शृणोमि। अनया रीत्या अपि परस्परं वयं सम्भाषणमाध्यमेन अभ्यासं कर्तुं पारयामः, शक्नुमः। तत्र अपि विचारः विधेयः। अत्र उपरि योगे अपि षष्ठी विभक्तेः प्रयोगः भवति। गृहस्य उपरि, उपरि तु प्रायः किं भवति, आकाशः भवति खलु। तत्र जलस्य कृते तत्र टेङ्की इत्यादयः भवन्ति। गृहस्य उपरि छदी अस्ति, गृहस्य उपरि आकाशः अस्ति, गृहस्य उपरि किं किम् अस्ति इति विचार्य भवन्तः उपरि योगे, उपरि योगे अपि किं भवति, मृत्युलोकस्य उपरि किम् अस्ति, भुवर्लोकः अस्ति, भुवर्लोकस्य उपरि स्वर्गलोकः अस्ति, स्वर्गलोकस्य उपरि जनलोकः अस्ति, जनलोकस्य उपरि तपोलोकः अस्ति, महर्लोकः अपि अस्ति तत्र। ततः तस्य लोकस्य उपरि सत्यलोकः अस्ति इति उपरि योगे कस्य उपरि कः अस्ति इति भवन्तः चिन्तयन्तु। समीचीनं।
हस्तः अस्ति, पुस्तकम् अस्ति। हस्तस्य उपरि पुस्तकम् अस्ति, पुस्तकस्य उपरि हस्तः अस्ति। कस्य उपरि कः अस्ति इति भवन्तः विचार्य पञ्चवाक्यानां रचनां कुर्वन्तु। समीचीनम्। अधः योगे अपि षष्ठी विभक्ति भवति। अधः योगे गृहस्य अधः कुट्टिमः अस्ति। कुट्टिमः इत्युक्ते तत्र भवति फ्लोर्, तत्र भूमिः इति वदन्ति। गृहस्य अधः कुट्टिमः अस्ति, कुट्टिमस्य अधः पृथिवी अस्ति, कटः अस्ति, कटस्य अधः किम् अस्ति? कटः अस्ति, कटस्य अधः भूमिः अस्ति। अधः योगे अपि षष्ठी विभक्ति भवति। अधः शब्दस्य प्रयोगं कृत्वा षष्ठी विभक्ते च प्रयोगं कृत्वा भवन्तः दशवाक्यानां पञ्चवाक्यानां रचनां कुर्वन्ति। विभज्य प्रयोगे अपि किं भवति? षष्ठी विभक्ति भवति। यथा विभज्य प्रयोगं नाम बालकः भाषते इति अस्ति। भाषते इति कथनेन वयं सर्वे न अवगच्छामः। तत्र क्री धातोः प्रयोगं कृत्वा बालकः भाषणं करोति इति कुर्मश्चेत् छात्रः पठति। पठति इत्यस्य विभज्य प्रयोगे भवति पठनं करोति। लिखति लेखनं करोति। हसति हसनं करोति। यथा छात्रः अस्ति पठति, छात्रः पठति, छात्रः पुस्तकस्य पठनं करोति। अत्र षष्ठी विभक्ति भवति। छात्रः युवकः चित्रस्य दर्शनं करोति। पश्यति इति न जानाति चेत् दर्शनं करोति। छात्रः चित्रस्य दर्शनं करोति। अत्र षष्ठी। माता पुत्रस्य पोषणं करोति। पुष्णाति इति वयं सर्वे न जानीमः। प्रारम्भे पुष्णाति इति न जानीमः। अत्र पोषणं करोति। अनया रीत्या विभज्य प्रयोगं कृत्वा गच्छति गमनं करोति। बालकः गृहस्य गमनं करोति। कृषकः क्षेत्रस्य खननं करोति। अनया रीत्या यदा क्रियापदस्य वयं विभज्यतया प्रयोगं कुर्मः तत्र अपि षष्ठी विभक्ते प्रयोगः तत्र सौकर्याय भवति। सरलतया वयं अत्र क्रियायाः विभज्य प्रयोगं कृत्वा सम्भाषणं कर्तुं शक्नुमः। इदानीं वयं सप्तमी विभक्ति विषये चिन्तनं कुर्मः। समयः अत्र 9:30 समयः अस्ति। अहं चिन्तयामि समयः इतोपि स्यात् मम कृते। अस्ति वा? समयः कियत् अस्ति? 9:30 पर्यन्तम् आसीत्। इदानीम् अहं किं करोमि? महानंद गुरु अत्र किं वदति? समयः समाप्तः एव सञ्जातः। समयः समाप्तः सञ्जातः। अस्तु, तर्हि अहं तत्र अन्ते अस्मि। सूक्ष्मतया विरमामि। किञ्चित् शृण्वन्तु। सप्तमी विभक्ति वृक्षे वानरः अस्ति। यथा आधारे अर्थे सप्तमी भवति। वृक्षे वानरः अस्ति, वृक्षे पत्राणि सन्ति, हस्तः अस्ति, हस्ते हस्ते पुस्तकम् अस्ति, हस्तः अस्ति, हस्ते कुञ्चिका अस्ति। कुञ्चिकायाः आधारः इदानीं हस्तः। अत्र आधारार्थे सप्तमी। ग्रामे जनाः सन्ति। तथैव विश्वासः भक्ति स्नेह प्रीति विषय अर्थे अपि सप्तमी विभक्ति भवति। समीचीनम्। विमलस्य कृष्णे विश्वासः, विमलस्य कृष्णे भक्तिः। समीचीनम्। विमलस्य गोविन्दे स्नेहः अथवा विमलः गोविन्दे स्निह्यति। अनया रीत्या प्रीति यत्र अस्ति, स्नेहः यत्र अस्ति, श्रद्धा यत्र भवति तत्रापि सप्तमी विभक्ते प्रयोगः भवति। अत्र वयम् अकारान्त शब्दानां प्रयोगं कृत्वा विभक्ति माध्यमेन वाक्यस्तरे उपपद विभक्तीनां च प्रयोगं कृत्वा अभ्यासं कृतवन्तः। अतः परं वयं पश्यामः अत्र अकारान्त पुल्लिङ्ग शब्दस्य रूपाणि दृष्टवन्तः।
तथैव अकारान्त नपुंसकलिङ्ग शब्द भवति धनं शब्द अत्र मया अत्र स्वीकृतम् अस्ति अहं स्वीकृतवान् अस्मि तस्य रूपाणि अपि धनं धनानि धनं धनानि तृतीया विभक्तितः आरभ्य सप्तमी पर्यन्तम् अकारान्त पुल्लिङ्ग एव इव रूपाणि भवन्ति तद् भवन्तः जानन्ति एव इदानीं वयं अकारान्त नपुंसके शब्दान् पश्यामः यथा द्वारं नपुंसकलिङ्गे शब्दाः सन्ति द्वारं फलकं फलकम् इत्युक्ते लेखनफलकं फलकम् इत्युक्ते पाटी पाटी इति अर्थः भवति वस्त्रं चित्रं पत्रं पुष्पं फलम् ओदनम् अन्नं द्रव्यं व्यजनं वातायनं पुस्तकं व्यजनम् इत्युक्ते भवति पंखा व्यजनं वातायनं ज्याल वातायनम् इति कथनेन ज्याल पुस्तकं जानन्ति फेनकं यदा वस्त्र प्रक्षालनं कुर्मः खलु वयं फेनकेन केन वस्त्राणि प्रक्षालयामः फेनकेन फेनकम् इत्युक्ते साबुन् दन्तफेनकं फेनकं साबुन् दन्तफेनकम् इत्युक्ते दन्तमञ्जन् इति समीचीनं युतकं युतकं एतदस्ति युतकं उपनेत्रं क्रीडनकं खेलौना गृहं भवनं जानन्ति मन्दिरं लोकयानम् इत्युक्ते लोकयानं बस् इदानीं लोकयानं न चलति कोरोना कारणेन लोकयानं न चलति जनाः बैक् यानेन भ्रमणं कुर्वन्ति वायुयानं न चलति जानन्ति उदग्रविमानं हेलिकाप्टर् इति उदग्रविमानद्वारा तत्र उद्धारः क्रियते आस्तरणं तन्ना इति भवति सङ्गणकं कंप्यूटर् इति जानन्ति यन्त्रं दिनं पात्रं मित्रम् अत्र उपर्युक्तानां शब्दानां विभक्ति माध्यमेन क्रियाया माध्यमेन च अभ्यासः कार्यः अत्र नपुंसकलिङ्गे ये शब्दाः प्रदत्ताः सन्ति प्रदर्शिताः सन्ति एतेषां शब्दानाम् अपि भवन्तः वाक्यरचनां कुर्वन्ति समीचीनं मम गृहे द्वारम् अस्ति मम पार्श्वे वस्त्रम् अस्ति अहं चित्रं पश्यामि अहं पत्रं लिखामि छात्रः पुष्पं सिनोति माता फलम् आनयति बालकः ओदनं स्वीकरोति पाचकः अन्नं पचति अनया रीत्या प्रत्येकस्य शब्दस्य अपि भवन्तः वाक्यरचनां कुर्वन्ति समीचीनं तथैव अग्रे अहं दर्शयामि इकारान्ताः शब्दाः सन्ति यथा रविः कविः यस्य शब्दस्य अन्ते इकारः अस्ति स भवति इकारान्तः शब्दः समीचीनं रविः कविः हरिः राष्ट्रपतिः उपाधिः कपिः प्रजापतिः ग्रन्थिः घूर्णिः गिर्नि इति तत्र मया लिखितं प्रायः प्रचलितः शब्दः नास्ति इति सन्धिः दुन्दुभिः वाद्यविशेषः तिथिः जानन्ति राशि नाभि इति जानन्ति एतेषां शब्दानां रूपाणि कथं भवति इति अत्र पश्यन्तु कविः कवयः कविं कवीन् कविना कविभिः कवये कविभ्यः कवे कविभ्यः कवेः कवीनां कवौ कविषु एतेषां शब्दानाम् अपि वाक्यस्तरे यथा वयम् अभ्यासम् अकारान्त शब्दस्य कृतवन्तः यथा कविः अस्ति अहं कविं पश्यामि द्वितीया अहं कविना सह पुस्तकालयं गच्छामि तृतीया अहं कवये लेखनीं ददामि चतुर्थी अहं कवेः पत्रं स्वीकरोमि पंचमी कवेः गृहं वीर्तामोडे अस्ति षष्ठी मम कवौ प्रीतिः अस्ति कवौ श्रद्धा अस्ति कवौ भक्तिः अस्ति अनया रीत्या रवि हरि राष्ट्रपति उपाधि कपि एतेषां समेषां सर्वेषाम् अपि शब्दानां भवन्तः स्वयं अभ्यासं कुर्वन्तु कालः न्यूनः अस्ति शब्दाः बहवः सन्ति
गुरवः विषयः प्रदत्ताः आसन् तत्र अकारान्त इकारान्त उकारान्त पर्यन्तानां शब्दानां तत्र परिचर्चा विधेया इति आसीत्। तत्र मया प्रारम्भे एव अधिकः कालः स्वीकृतः। उकारान्ताः पुंसि शब्दाः इत्थं सन्ति गुरुः, प्रभुः, क्रीडालु, क्रीडापटुः। गुरुः जानन्ति, प्रभुः जानन्ति, क्रीडालु इति खेलाडी, क्रीडापटु इति राम्रो खेलाडी, परशु, परशु इति वञ्चरो, परशुरामः अस्ति खलु तस्य हस्ते परशु भवति, परशुरामः परशु। जानु इति घोडा, घोडा भवति। कटुः, कटुवाक्यं, कटुवाक्यं न वदतु इति वदन्ति, कटु इत्युक्ते पीरो इति भवति। पशुः जानन्ति, जन्तुः, लघुः, धातुः, कुधातु, धातु इत्युक्ते धातु, कुधातु इत्युक्ते यः सम्यक् धातु नास्ति कुधातु। भीरुः, वेपथुः, भीरु इत्युक्ते यः भयम् अनुभवति स भीरु। वेपथुः इत्युक्ते कम्पनं। वेपथुश्च शरीरे मे रोमहर्षश्च जायते इति अर्जुन श्रीकृष्णं प्रति वक्ति। वेपथुः इत्युक्ते कम्पनं। दस्युः इत्युक्ते डाकु, शत्रुविशेषः। तन्तु धागो इति। दद्रुः दाद्, तत्र चर्मरोगः भवति। दद्रुः गुरुः शीघ्रमेव समापनीयम्। अस्तु, समाप्तं समाप्तं। परमाणुः पलाण्डु। अनया रीत्या वयम् अद्य अकारान्त इकारान्त उकारान्त शब्दानाम् अभ्यासं यथासम्भवं कृतवन्तः इति उक्त्वा मम वचनम् अत्र विरमामि। धन्यवादाः, प्रणामाः सन्तु।